नमस्सर्वेभ्यः अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। इदानीं सृष्टिप्रक्रिया नाशप्रक्रिया इति इदानीं पठामः। दीपिकायां वायोः निरूपणप्रसङ्गे सृष्टिप्रक्रिया उक्ता वर्तते। इदानीं कार्यरूपपृथ्व्यादिचतुष्टयस्य उत्पत्तिविनाशक्रमः कथ्यते। ईश्वरस्य चिकीर्षावशात् परमाणुषु क्रिया जायते। ततः परमाणुद्वयसंयोगे सति द्वेणुकम् उत्पद्यते। द्विभिः द्वेणुकैः त्रेणुकम् उत्पद्यते। एवं चतुरणुकादिक्रमेण महती पृथ्वी, महत्यापः, महत्तेजः, महान् वायुः उत्पद्यते। एवम् उत्पन्नस्य कार्यद्रव्यस्य सञ्जिहीर्षावशात् क्रियया परमाणुद्वयविभागे द्वेणुकनाशः इत्येवं पृथ्व्यादिनाशः। असमवायिकारणनाशात् द्वेणुकनाशः, समवायिकारणनाशात् त्रेणुकनाशः इति सम्प्रदायः। सर्वत्र असमवायिकारणनाशात् द्रव्यनाशः इति नवीनाः। किं पुनः परमाणुसद्भावे प्रमाणम् उच्यते। जालसूर्यमरीचिस्थं सर्वतः सूक्ष्मतमं यत् द्रव्यम् उपलभ्यते तत् सावयवं चाक्षुषद्रव्यत्वात् घटवत्। त्रेणुक अवयवः अपि सावयवः महदारम्भकत्वात् कपालवत्। यः द्वेणुक अवयवः स एव परमाणुः, स च नित्यः, तस्यापि कार्यत्वे अनवस्थाप्रसङ्गात्। सृष्टिप्रलयसद्भावे धाता यथापूर्वम् अकल्पयत् इत्यादि श्रुतिरेव प्रमाणम्। सर्वकार्यद्रव्यध्वंस अवान्तरप्रलयः, सर्वभावकार्यध्वंसः महाप्रलयः इति विवेकात्। तर्हि इदानीं तत्र परमाणुसिद्धिः इति वयम् अत्र पश्यामः। तत्र परमाणुसिद्धिः इत्युक्ते कार्यं कारणात् प्राक् असत् एव इति असत्कार्यवादः उपपादितः। प्रलयक्रमः अपि अत्र उक्तः अस्ति। अत्र परमाणुः कथं सिद्धः? परमाणुभिः एव कार्यस्य उत्पत्तिः भवति इति नैयायिकानां मतमस्ति। अत्र अनुमानप्रमाणेन परमाणुः सिद्धः। घटस्य समवायिकारणं वर्तते कपालः, इत्युक्ते उपादानकारणं कपालः। कपालस्य समवायिकारणं कपालावयवः कपालिका। द्वयोः कपालिकयोः संयोगेन कपालः उत्पन्नः। कपालद्वयसंयोगेन घटः उत्पद्यते इति क्रमः। एका कपालिका कथम् उत्पन्ना इति चेत् कपालिका अवयवद्वयसंयोगात् कपालिका उत्पद्यते। कपालिका अवयव कथम् उत्पद्यते इति चेत् कपालिका अवयवद्वयसंयोगात् कपालिका अवयवः उत्पद्यते। कपालिका अवयवः कथं जायते इति चेत् कपालिका अवयवद्वयसंयोगात् जायते इति एवं क्रमः तत्र वर्तते। तर्हि चतुरणकं पञ्चकसंयोगात् कपालिका अवयवः उत्पद्यते। चतुरणकं त्रेणुकचतुष्टयसंयोगात् उत्पद्यते। त्रेणुकं द्वेणुकत्रयसंयोगात् त्रेणुकं जायते। परमाणुः वर्तते, परमाणुद्वयसंयोगात् द्वेणुकं, द्वेणुकत्रयसंयोगात् त्रेणुकं, त्रेणुकचतुष्टयसंयोगात् चतुरणकम् इति एवं रीत्या अत्र क्रमः वर्तते। परमाणुः अवयवसंयोगात् परमाणुः उत्पद्यते। तर्हि परमाणुः अवयवसंयोगात् एव जायते। तर्हि इदानीं तत्र अन्ततो गत्वा परमाणौ अपि अवयवाः सन्ति वा? यदि परमाणौ अपि अवयवाः सन्ति, तस्यापि अवयवाः सन्ति, पुनः तस्यापि अवयवाः सन्ति इति वयं वदामः चेत् तत्र कुत्रापि पर्यवसानं न भवति, अनवस्थादोषः जायते। तादृशदोषनिवारणार्थम् एकत्र पर्यवसानं कृतं वक्तव्यं। तादृशपर्यवसानं यद् स्थानमस्ति तदेव परमाणुः। अति सूक्ष्मं वर्तते, ततोपि सूक्ष्मं नास्ति। अतः परमाणुभ्यः घटादीनाम् उत्पत्तिः अङ्गीक्रियते नैयायिकाः। अत्र अनुमानप्रक्रिया प्रदर्शनीया। अत्र परमाणुसिद्धिः इति सूक्ष्मं रजः सावयवं साक्षिकद्रव्यत्वात् घटवत्।
तर्हि त्रेणुकावयवः सावयवः महदारम्भकत्वात् तन्तुवत्। तर्हि द्वेणुक अवयवः, द्वेणुकस्य यः अवयवः सः एव परमाणुः। तस्यापि सावयवत्वे मेरुसत्सपयोः तुल्यपरिमाणापत्तिः। इदानीं घटः वर्तते, तस्य नाशः भवति। घटः कपाले वर्तते, कपालः तद् अवयवे वर्तते। घटः कपालात् उत्पद्यते, कपालद्वयसंयोगेन घटः उत्पद्यते। कपालः तद् अवयवात् उत्पद्यते, तदवयवः तदवयवावयवात् उत्पद्यते इति एवं पञ्चाणुकपर्यन्तं वयम् आगच्छामः। पञ्चाणुकं चतुरणकात् उत्पद्यते, चतुरणकानां पञ्चानां संयोगेन पञ्चाणुकम् उत्पद्यते। चतुरणकं त्रेणुकात् उत्पद्यते, द्वेणुकं परमाणुकात् उत्पद्यते। परमाणुः तद् अवयवात् उत्पद्यते इति वयं वदामः चेत् तदानीम् अनवस्थादोषः भवति। इदानीं ये तत्र सूक्ष्मं रजः वर्तते, धूलिकणः, ये अस्माकं गवाक्षः वर्तते, गवाक्षात् सूर्यकिरणाः यदा धूलिकणाः यदा आगच्छन्ति वातायनतः, यदि सूर्यकिरणाः अन्तः प्रविशन्ति तदा तान् वयं पश्यामः चेत् तत्र सूक्ष्मरूपेण रजसां सञ्चारः दृश्यते। धूलिकणाः एव ते। सूक्ष्मं रजः यद् दृश्यते तद् रजः एव त्रेणुकम् इति वदामः। तद् त्रेणुकं सावयवः वर्तते, तस्य अवयवाः वर्तन्ते। प्रवृत्तिः एव महत्रूपं गुणः वर्तते, महत्रूपं गुणः वर्तते। इत्युक्ते यत्र महत्त्वम् इति परिमाणं वर्तते तदेव वयं प्रत्यक्षीकर्तुं शक्नुमः। यस्य उद्भूतं रूपं स्पष्टतया द्रष्टुं शक्नुमः, अपि च महत्परिमाणं वर्तते, तदेव तस्यैव प्रत्यक्षयोग्यता वर्तते। इत्युक्ते धर्मद्वयम् अपेक्षितं प्रत्यक्षार्थम्, उद्भूतरूपम् अनन्तरं महत्त्वं। तत्र त्रेणुकम् इति यद् वदामः तत्र त्रेणुकं प्रत्यक्षं भवति। धूलिकणाः ये वर्तन्ते ते सर्वे तत्र त्रेणुकानि इति वक्तुं शक्नुमः। त्रेणुके उद्भूतरूपं महत्परिमाणं च वर्तते इति कृत्वा अस्माकं प्रत्यक्षं भवति। त्रेणुकप्रभृति एव महत्त्वम् अङ्गीक्रियते। सूक्ष्मं रजः सावयवं साक्षुषद्रव्यत्वात् घटवत्। अवयवसहितः यः वर्तते सः सावयवः। कपालद्वयेन घटः जायते, कपालद्वयसंयोगेन घटः जायते। कपालद्वयम् अत्र अवयवपदेन कथ्यते। घटे अस्माकम् अनुमानवाक्यमस्ति सूक्ष्मं रजः सावयवं चाक्षुषद्रव्यत्वात् घटवत्। घटे चाक्षुषद्रव्यत्वं वर्तते, इत्युक्ते तत्र चक्षुर्जन्यज्ञानविषयत्वम् एव चाक्षुषत्वम्। इत्युक्ते घटस्य अस्माकं प्रत्यक्षं भवति, चक्षुषा द्रष्टुं शक्नुमः। चाक्षुषं यत् प्रत्यक्षं तद् विषयः भवति घटः। द्रव्यत्वमपि घटे वर्तते, घटः द्रव्यम्, अतः चाक्षुषद्रव्यत्वं घटे आगतं। सावयवत्वमपि घटे वर्तते। घटः कपालद्वयसंयोगेन घटः जातः, तथा सावयवत्वमपि वर्तते। चक्षुषा ग्रहीतुं शक्यते घटः इति कृत्वा घटे चाक्षुषत्वम् अपि आगतं। द्रव्यत्वमपि घटे वर्तते इति कृत्वा चाक्षुषद्रव्यत्वं घटे अस्ति, सावयवत्वमपि घटे अस्ति। यतोहि कपालद्वयम् एव अवयवः अस्ति। यथा घटस्य चाक्षुषद्रव्यत्वं सावयवत्वं वर्तते तद्वत् रजसः अपि वर्तते। अत्र रजः एव अत्र साध्यं वर्तते, रजः एव अत्र पक्षः, साध्यं वर्तते सावयवत्वं, हेतुः अस्ति चाक्षुषद्रव्यत्वम् इति हेतुः। तत्र रजः तु सूक्ष्मं वर्तते, तत्र चाक्षुषत्वम् अस्ति, वयं द्रष्टुं शक्नुमः। द्रव्यत्वमपि तत्र अस्ति, अतः अत्र व्याप्तिः अस्ति। यत्र यत्र चाक्षुषद्रव्यत्वं तत्र तत्र सावयवत्वम्। इदानीं जालसूर्यमरीचिस्तं यद् सूक्ष्मं रजः, अत्र गवाक्षः अस्ति, गवाक्षात् यत्र सूर्यकिरणाः आगच्छन्ति, धूलिकणाः आगच्छन्ति, तत्र सूक्ष्म रजः वर्तते। तद् सूक्ष्मरजः सावयवं, तदेव रजः त्रेणुकपदेन वयं वदामः। त्रेणुकं सावयवम् इति इदानीं ये रजकणाः सन्ति ते सावयवाः सन्ति इति इदानीं सिद्धं। तत्र चाक्षुषद्रव्यत्वं वर्तते,
यथा घटः इदम् अनुमानं साधकम् इति वक्तुं शक्यते। अत्र यः अनुमानं सिद्धं सः एव अग्रिमे अनुमाने पक्षः भवति। त्रेणुक अवयवः अनेन सिद्धः। अग्रिम अनुमाने त्रेणुक अवयवः सावयवः महदारम्भकत्वात् तन्तुवत् दृष्टान्तः हेतुः महदारम्भकत्वं साध्यमस्ति सावयवत्वं पक्षः अस्ति त्रेणुक अवयवः महदारम्भकत्वं तन्तौ वर्तते। तन्तुः तत्र बहूनाम् अवयवानां योगेन बहूनां परमाणूनां योगेन तत्र पटस्य निर्माणं जातं। पटः इति महत् पदार्थः। तस्मिन् महत्त्वं वर्तते इत्युक्ते उद्भूतरूपं वर्तते, प्रत्यक्षत्वं वर्तते, महत्त्वं वर्तते। त्रेणुकात् आरभ्य पटपर्यन्तं सर्वत्र महत्त्वं वर्तते। महान् यः पदार्थः तस्य जनकत्वं यत्र अस्ति तत्र महदारम्भकत्वं वर्तते। तन्तौ महदारम्भकत्वम् अस्ति, हेतुः अस्ति। महदारम्भकत्वम् इति हेतुः तन्तौ वर्तते। तन्तौ सावयवत्वम् अपि वर्तते। तन्तोः अवयवाः सन्ति। यत्र यत्र महदारम्भकत्वं तत्र तत्र सावयवत्वम् अपि अस्ति। त्रेणुक अवयवे महदारम्भकत्वम् अस्ति। त्रेणुक अवयवः त्रेणुकस्य उत्पत्तिं करोति। तच्च त्रेणुकं महत्पदार्थः। अत्र त्रयाणां रेणुकानां योगेन त्रयणुकम् उत्पद्यते। महत्परिमाणयुक्तः पदार्थः त्रेणुकं। तर्हि त्रेणुके महत्त्वं वर्तते, महतारम्भकत्वं त्रेणुक अवयवे अस्ति। अतः हेतुः अस्ति पक्षे, साध्यमपि अस्ति। त्रेणुक अवयवः सावयवः व्याप्तिः अस्ति, अतः तस्मिन् महदारम्भकत्वम् अस्ति। द्वेणुकसिद्धिः जाता। त्रेणुक अवयवः सावयवः महदारम्भकत्वात् तन्तुवत् इति अनुमानमेव द्वेणुकसाधकम् अनुमानं। स च अवयवः द्वेणुकं। त्रेणुक अवयवः सावयवः एवमेव अग्रे गन्तुं शक्नुमः। कुत्रचित् अस्माभिः पर्यवसानं कर्तव्यं। द्वेणुक अवयवः एव परमाणुः। तस्यापि सावयवत्वे मेरुसर्पयोः तुल्यपरिमाणापत्तिः। द्वेणुक अवयवस्य सावयवत्वं साधयित्वा स च अवयवः यः अस्ति सः अणुः अपि च परमः, अतः परमाणुः। इतः अग्रे उत्कृष्टं किमपि नास्ति। महत्त्वं त्रेणुकात् आरभ्य घटपर्यन्तम् अस्ति। आकाशे अपि अस्ति महत्त्वं। यत् उत्कृष्टं महत् तदेव परममहत् इति वदामः। ततोपि उत्कृष्टं किमपि नास्ति। आकाशे परममहत् परिमाणं वर्तते, यतोहि उत्कृष्टं महत्त्वं वर्तते। तद्वत् त्रेणुकमपि तद्वदेव त्रेणुके अपि महत्त्वं वर्तते। त्रेणुके महत्परिमाणं वर्तते, तच्च अत्यन्तम् अपकृष्टमस्ति। आकाशे उत्कृष्टमहत्त्वं वर्तते, त्रेणुके अत्यन्तम् अपकृष्टं वर्तते। ततोपि अपकृष्टं तु नास्ति। अणुस्थले अपि तथैव द्वेणुके अणुपरिमाणम् अस्ति, द्वेणुक अवयवे अपि अणुपरिमाणम् अस्ति, अवयवे अपि अणुपरिमाणम् अस्ति। अग्रे अग्रे परिमाणानां धारा एव अस्ति इति स्यात्। कुत्रचित् पर्यवसानं वक्तव्यम्। अणोः यः अणुः अस्ति सः एव परमाणुः, ततोपि उत्कृष्टः नास्ति। महत्परिमाणे यत् अत्यन्तं बृहत् तदेव उत्कृष्टं महत्। अणुपरिमाणे उत्कर्षः कदा लभ्यते इत्युक्ते सूक्ष्मे अपि यः सूक्ष्मः सः एव उत्कृष्टः सूक्ष्मः इति उच्यते। तर्हि द्वेणुकम् एव सूक्ष्मं, तदपेक्षया सूक्ष्मं वर्तते द्वेणुक अवयवः। अणोः अपि अणुः अयं वर्तते इति कृत्वा अत्र एव पर्यवसानं कर्तव्यम् इति कृत्वा अयमेव यः द्वेणुक अवयवः वर्तते सः अणुः, न केवलम् अणुः किन्तु उत्कृष्टः अणुः, स एव परमाणुः। पुनः तद् अवयवसाधनार्थं न गन्तव्यम्। अतः द्वेणुक अवयवः एव परमाणुः। तस्यापि सावयवत्वे मेरुसर्षपयोः तुल्यपरिमाणापत्तिः। सर्षपः इत्युक्ते मस्टर्ड् सीड्स् इत्यर्थः। सर्षपस्य अवयवः अस्ति, तस्यापि अवयवः अस्ति, तस्यापि अवयवः अस्ति इति अग्रे अग्रे गच्छामः। कुत्रापि पर्यवसानं नास्ति। अनन्ताः अवयवाः लभ्यन्ते सर्षपस्य कृते।
सर्षपस्य अनन्ताः अवयवाः सन्ति। मेरुपर्वतः इति वयं स्वीकुर्मः चेत् मेरुपर्वतस्य कश्चन अवयवः अस्ति, तस्य अवयवः अस्ति, तस्य अवयवः अस्ति, अग्रे अग्रे गच्छामः चेत् कुत्रापि पर्यवसानं नास्ति। मेरुपर्वतस्यापि अनन्ताः अवयवाः लभ्यन्ते। मेरुपर्वतस्य अनन्ताः अवयवाः, सर्षपस्यापि अनन्ताः अवयवाः सन्ति चेत् द्वयोः तुल्यं स्यात्। अवयवत्वात् तौल्यं स्यात् उभयोः स्वरूपे। यद्यपि उभयोः स्वरूपे भेदः अस्ति तथापि अनन्तावयवात् तौल्यं स्यात्। परन्तु लोके अनयोः तुल्यतां न अङ्गीकरोति कोऽपि, लोके कोऽपि न अङ्गीकरोति। तर्हि अनवस्थादोषः अस्ति पर्यवसानं विना। कुत्रचित् पर्यवसानं कर्तव्यं। द्वेणुक अवयवः यः सिद्धः परमाणुरूपः सः एव उत्कृष्टपरमाणुः। द्वेणुक अवयवः यः परमाणुः सः निरवयवः। तत्र एव पर्यवसानं कुर्मः इति नैयायिकानाम् आशयः। यः द्वेणुक अवयवः सः एव परमाणुः इति विद्यति इति अत्र किञ्चित् पीठिकारूपेण इदानीम् उक्तं। तर्हि अत्र अस्माकं ग्रन्थे यद् वाक्यमस्ति तद् वयम् इदानीं पठामः। तत्र अस्माभिः उक्तम् इदानीं कार्यरूपपृथ्व्यादिचतुष्टयस्य उत्पत्तिविनाशक्रमः वयं पश्यामः। इदानीं तत्र पृथ्वी जल तेज वायु इत्यत्र नित्यरूपम् अनित्यरूपम् इति दृष्टं खलु। नित्यं परमाणादि, अनित्यं कार्यरूपम् इति दृष्टं खलु। कार्यरूपस्य पृथ्वी वायु तेजः जलस्य जलानाम् एतेषाम् उत्पत्तिविनाशक्रमः इदानीम् उच्यते। तर्हि ईश्वरस्य चिकीर्षावशात् परमाणुषु क्रिया जायते। यदा ईश्वरेण सङ्कल्पः कृतः इदानीं सृष्टिः भवतु इति सङ्कल्पः कृतः तदानीम् अत्र सृष्टिप्रक्रिया आरभ्यते। यदा प्रलयानन्तरं पुनः सृष्टेः आरम्भः भवति तदा ईश्वरस्य इच्छा अस्ति, सृष्टेः चिकीर्षा अस्ति, कर्तुम् इच्छा वर्तते। तस्याः इच्छया एव परमाणुषु क्रिया उत्पद्यते। चिकीर्षावशात् इत्युक्ते कर्तुम् इच्छावशात् क्रिया जायते, परमाणुषु क्रिया जायते। ततः परमाणुद्वयसंयोगे सति द्वेणुकम् उत्पद्यते। यदा द्वौ परमाणु परस्परं मिलतः तदानीं द्वयोः परमाणुयोः मेलनं यदा भवति तदानीं द्वेणुकम् इति कश्चन नूतनः पदार्थः जायते। परमाणुद्वयसंयोगे द्वेणुकं जायते। त्रिभिः एव द्वेणुकैः त्रेणुकम् उत्पद्यते। यदा त्रीणि द्वेणुकानि परस्परं मिलन्ति तदा त्रेणुकम् इति स्थूलः पदार्थः जायते। तस्यैव मया उक्तं तत्र महत्त्वं वर्तते, उद्भूतरूपं वर्तते, अतः प्रत्यक्षं भवति इति। एवं चतुर्णकादिक्रमेण महती पृथ्वी, महत्यः आपः, महत्तेजः, महान् वायुः उत्पद्यते। अनेन एव क्रमेण तत्र परमाणूनां मेलनं इत्युक्ते चतुर्णां त्रेणुकानां मेलनेन चतुरणकम् इति, पञ्चानां चतुरणकानां मेलनेन पञ्चाणुकम् इति एवं रीत्या इति एवं क्रमेण तत्र परमाणूनां संयोगेन अनेन क्रमेण विशाला पृथ्वी, जलम्, अग्निः, विशालं जलं, विशालः अग्निः, विशालः वायुः इति क्रमशः एतेषां कार्यरूपा पृथ्वी, रूपाः आपः, कार्यरूपं तेजः, कार्यरूपः वायुः एतेषाम् उत्पादनं भवति। सञ्जिहीर्षावशात् क्रिया परमाणुद्वयविभागे द्वेणुकनाशः इत्येवं यदुक्तं तत्र यदा ईश्वरस्य संहारस्य इच्छा, सञ्जिहीर्षा संहारस्य इच्छा, प्रलयस्य इच्छा, तदा परमाणुषु तत्र किं भवति, परमाणुषु सङ्गीर्षावशात् क्रियया परमाणुद्वयविभागे द्वेणुकनाशः, परमाणुद्वयविभागे द्वेणुकनाशः इत्येवं पृथ्व्यादिनाशः। तत्र किम् उक्तम् इति चेत् परमाणुद्वयसंयोगात् द्वेणुकं जायते। इदानीं परमाणुद्वये संयोगस्य विपरीतं विभागः यदा जायते, विभागक्रिया जायते
तदानीं द्वेणुकस्य नाशः भवति। द्वेणुकस्य नाशः भवति चेत् अतः त्रेणुकस्य नाशः, एवं रीत्या चतुर्णकस्य नाशः इति एवं रीत्या अन्ततो गत्वा कार्यरूप पृथ्वी इत्यस्याः नाशः इत्येवं कार्यरूप जलं वायु तेजः इत्येतेषां नाशः भवति इति इदानीं महाभूतानां विनाशः एवं भवति। सञ्जिहीषा इत्युक्ते उपसंहर्तुम् इच्छा, विभागः इत्युक्ते पृथक्करणं। प्रथमं संयोगः, संयोगेन सृष्टिः, विभागेन नाशः। तर्हि इदानीं असमवायिकारणनाशात् द्वेणुकनाशः, तत्र गुणः एव असमवायिकारणं भवति। समवायिकारणम् असमवायिकारणम् इति वयम् अग्रे पठिष्यामः। तत्र असमवायिकारणं, कारणं समवायिकारणम् असमवायिकारणं निमित्तकारणम् इति। समवायिकारणम् इत्युक्ते सामान्यतया गुणः एव असमवायिकारणं। संयोगद्वयं, परमाणुद्वयसंयोगात् द्वेणुकं जायते, परमाणुद्वयसंयोगः इति यः अस्ति सः एव असमवायिकारणं वर्तते द्वेणुकस्य। तर्हि तादृश असमवायिकारणनाशात् द्वेणुकनाशः इति प्राचीननैयायिकानां मतम्। असमवायिकारणस्य नाशेन द्वेणुकस्य नाशः भवति इति प्राचीननैयायिकानां मतं। समवायिकारणनाशात् त्रेणुकनाशः इति सम्प्रदायः। प्राचीनानां समवायिकारणस्य नाशेन एव त्रेणुकनाशः भवति इति वदन्ति। परन्तु नवीननैयायिकाः तु तेषां मतमस्ति सर्वेषु द्रव्येषु नाशः केवलम् असमवायिकारणम् एव, संयोगादिनाशानाम् एव नाशेन एव द्रव्यस्य नाशः भवति इति नवीनानाम् अत्र मतमस्ति। तर्हि इदानीं तत्र यदा ईश्वरस्य संहारस्य इच्छा भवति तदा परमाणवः विभज्यन्ते, येन द्वेणुकस्य नाशः भवति, अन्ते च सम्पूर्णसृष्टेः नाशः भवति इति अत्र नैयायिकानां मतम्। अत्र यदा ईश्वरस्य सृष्टेः इच्छा भवति तदानीं परमाणुषु क्रिया भवति, तदानीं द्वयोः परमाणोः मेलनेन द्वेणुकं, त्रिभिः द्वेणुकैः त्रेणुकम्, एवं प्रकारेण क्रमेण स्थूला पृथ्वी जलं तेजः वायुः च जायन्ते। यदा ईश्वरस्य संहारस्य इच्छा सञ्जिहीर्षा भवति तदा परमाणवः विभज्यन्ते, येन द्वेणुकस्य नाशः भवति, अन्ते च सम्पूर्णसृष्टेः नाशः जायते। इदानीं तत्र अन्तिमपरिच्छेदे किम् उक्तं, किं पुनः परमाणुसद्भावे प्रमाणम् इति तस्यैव विवरणं मया सम्पूर्ण विस्तृततया दत्तमस्ति। तत्र मरीचिस्तं सर्वतः सूक्ष्मतमं यत् द्रव्यम् उपलभ्यते तद् सावयवम्। यदा गवाक्षछिद्रेण सूर्यकिरणः आगच्छति तत्र यः लघुकणः दृश्यते त्रेणुकं, तस्यापि अवयवाः भवेयुः। यः द्वेणुक अवयवः सः एव परमाणुः, स च नित्यः। द्वेणुकस्य यः भागः सः परमाणुः अस्ति, परमाणुः नित्यः अस्ति, यतः तस्य पुनः खण्डनं विभागः न शक्यते। तर्हि अत्र महदारम्भकत्वम् इति अत्र पारिभाषिकशब्दः अस्ति। महत् इत्युक्ते विशालस्य द्रव्यस्य आरम्भकत्वं, विशालद्रव्यस्य उत्पादकत्वम् इति अर्थः। विशालद्रव्यस्य उत्पादकम्, ओके। महत् इति यद् परिमाणम् अस्ति, महत् परिमाणम् तत्र पदार्थेषु महत् परिमाणम् अस्ति चेत् एव वयं द्रष्टुं शक्नुमः। आरम्भकत्वं नाम जनकत्वम्, अर्थात् निर्माणक्षमता। अतः महत् आरम्भकत्वं नाम तादृशधर्मः येन लघु अवयवानां मेलनं भूत्वा एकः विशालः पदार्थः निर्मितः भवति, यस्य महत् परिमाणं भवति, तादृशद्रव्यस्य निर्माणं भवति। ओके। परमाणुसद्भावे प्रमाणम् इति अत्र पृच्छति। त्रेणुक अवयवः अपि सावयवः महदारम्भकत्वात् कपालवत् इति अत्र अनुमानप्रयोगः अस्ति। गवाक्षछिद्रेण ये सूर्यकिरणाः आगच्छन्ति तेषु ये लघुकणाः त्रेणुकानि दृश्यन्ते तेषु महत्त्वं वर्तते, यतोहि चक्षुषा द्रष्टुं शक्यते। यत्किमपि महद्द्रव्यं वर्तते तस्य निर्माणं केनचित् लघ्वन्तरेण अवयवेन एव भवति।
यथा कपालस्य विषये मया उक्तं, कपालस्य घटस्य विषये मया उक्तं, घटः कपालद्वयसंयोगेन जाता, कपालः तु कपालिका, तस्य कपालिक अवयवः यः अस्ति कपालिका, तया कपालिकानां संयोगेन कपालः जायते इति अत्र उक्तम्। एवं तत्र त्रेणुकस्य अवयवाः अपि महदारम्भकाः सन्ति। तत्र महत्वम् इति तु परिमाणमस्ति। तर्हि यदा कश्चन पदार्थः महत् अस्ति तर्हि तस्य अवयवेषु महदारम्भकत्वम् अवश्यमेव भवति। एतदेव ज्ञापयति यत् त्रेणुकस्य अवयवाः सन्ति, तेषु पुनः अवयवाः च सन्ति, परन्तु परमाणौ अवयवाः कुत्रचित् पर्यवसानं कर्तव्यम्, अतः परमाणौ अवयवाः न सन्ति इत्येव अङ्गीक्रियते। त्रेणुकस्य अवयवाः सन्ति, त्रेणुके महदारमकत्वं वर्तते, सावयवः वर्तते, यथा कपाले अपि सावयवत्वम् अस्ति, महदारमकत्वमपि वर्तते। घटस्य खण्डाः कपालाः ये सन्ति तेषां संयोगेन एव घटस्य निर्माणं भवति। तथैव त्रेणुकस्य अवयवेषु महदारम्भकत्वं वर्तते, तेषां मेलनेन एव त्रेणुकं जायते। त्रेणुक अवयवः सः एव परमाणुः, स च नित्यः। त्रेणुकस्य यः सूक्ष्मतमः अवयवः अस्ति स एव परमाणुः इति उच्यते। अयं परमाणुः नित्यः अस्ति, यतः तस्य पुनः खण्डनं न सम्भवति। तत्र एव पर्यवसानम् अस्माभिः क्रियते अनवस्थादोषस्य निवारणार्थम्। यदि परमाणोः अपि अवयवाः भवेयुः तर्हि तस्य अवयवाः पुनः तस्य अवयवाः पुनः तस्य अवयवः इति अनवस्थादोषः जायते। अतः विभागस्य अन्त्यसीमा परमाणुः इत्येव अस्माभिः अङ्गीकरणीयः। तर्हि सृष्टिप्रलयसद्भावे दाता यथा पूर्वम् अकल्पयत् इत्यादि श्रुतिरेव प्रमाणं। तत्र वेदवाक्यम् एव प्रमाणं। जगतः सृष्टि तथा विनाशः भवति इति विषये वेदाः एव अत्र अस्माकं प्रमाणं भवन्ति। तत्र ऋग्वेदे उक्तमस्ति यद् ईश्वरः पूर्वं सृष्टिं दृष्ट्वा पुनः नूतनसृष्टिं करोति इति। तदनन्तरं तत्र अन्ते प्रलयस्य विषये अत्र उक्तमस्ति, सर्वकार्यद्रव्यध्वंसः अवान्तरप्रलयः सर्वभावकार्यध्वंसः महाप्रलयः इति विवेकात्। अस्य विषये अग्रिमवर्गे वक्ष्यते। अस्तु, अत्र स्थगनं कुर्मः। धन्यवादाः, नमस्काराः।